ओम श्री गुरुभ्यो नमः। अमरकोशः कालवर्गः कालोदिष्टोऽप्यनेहाभि समयोऽप्यथ पक्षतिः प्रतिपद्वे इमे स्त्रीत्वे तदाद्यास्तिथयोद्वयोः घस्रो दिनाहनीवातु क्लीबे दिवसवासरौ प्रत्यूषो हर्मुहङ्कल्यमुषः प्रत्युषसि अपि व्युष्टं विभातं द्वे क्लीबे पुंसि गोसर्ग इष्यते प्रभातं च दिनान्ते तु सायं सन्ध्या पितृप्रसूः प्राह्नापराह्नमध्याह्न स्त्रीसन्ध्यमधसर्वरी निशा निशीथिनी रात्रिस्त्रियामा क्षणदाक्षपा विभावरी तमस्विन्यो रजनी यामिनी तमी तमिस्रा तामसी रात्रिर्ज्योत्स्नी चन्द्रिकयान्विता आगामि वर्तमानाहर युक्तायां निशिपक्षिणी गणरात्रं निशा बह्व्यः प्रदोषो रजनीमुखम् अर्धरात्र निशीथौ द्वौ याम प्रहरौ समौ सपर्वसन्धिः प्रतिपत्पञ्चदश्योर्यदन्तरम् पक्षान्तो पञ्चदश्यौ द्वे पौर्णमासीत् पूर्णिमा कलाहीने सानुमतिः पूर्णे रागादिशाकरे अमावास्या त्वमावस्या दर्शः सूर्येन्दुसङ्गमः सा दृष्टेन्दुस्सिनीवाली सा नष्टेन्दुकलाकुः उपरागो ग्रहो राहुग्रस्ते त्विन्दौ च पूष्णि च सोपप्लवो परक्तौ द्वावग्न्युत्पाद उपाहितः एकयोक्त्या पुष्पवन्तौ दिवाकरनिशाकरौ अष्टादश निमेषास्तु काष्ठात्रिंशत्तुताः कला तास्तु 30 क्षणस्ते तु मुहूर्तो द्वादशास्त्रियाम् ते तु 30 होरात्रः पक्षस्ते 15 च पक्षौ पूर्वापरौ शुक्लकृष्णौ मासस्तुता उभौ द्वौ मार्गादिमासौ स्यात् ऋतुस्तैरयनं त्रिभिः अयने द्वे गतिरुदक्षिणार्कस्य वत्सरः समरात्रिन्दिवे काले विषुवञ्च तत् पुष्ययुक्ता पौर्णमासे पौषी मासे तु यत्र सा नाम्ना सपौषो माघाद्याश्चैवमेकादशा परे मार्गशीर्षे सह मार्ग आग्रहायणिगश्च सः पौषे तैषसहस्यौ द्वौ तबामागेथ फाल्गुने स्यातपस्य फाल्गुनिगस्याच्चैत्रे चैत्रिको मधुः वैशाखे माधवो राधो ज्येष्ठे शुक्रशुचिस्त्वयम् आषाढे श्रावणे तु स्यान्नभा श्रावणिगश्च सः स्युर्नभस्य प्रौष्ठपद भाद्रभाद्रपदा समाः स्यादाश्विन इषोऽप्याश्वयुजोऽपि स्यात्तु कार्तिके बाहुलोर्जो कार्तिको हेमन्तशिशिरो स्त्रियां वसन्ते पुष्पसमयः सुरभिर्ग्रीष्म उष्मगः निदाग उष्णोपगम उष्ण ऊष्मागमस्तपः स्त्रियां भूम्नि वर्षादशरस्त्रियां षडमी ऋतवः पुंसि मार्गादीनां युगैः क्रमात् संवत्सरो वत्सरोऽब्धो हायनो स्त्रीशरत्समाः मासेन स्यादहोरात्रः पैत्रो वर्षेण दैवतः दैवे युगसहस्रे द्वे ब्राह्मः कल्पौ तुतो नृणां मन्वन्तरं तु दिव्यानां युगानामेकसप्ततिः संवर्तः प्रलयः कल्पः क्षयः कल्पान् दैत्यपि अस्त्रीपङ्गं पुमान् पापं किल्बिषकल्मषं कलुषं वृजिनैनोघमंहो दुरितदुष्कृतं स्याद्धर्ममस्त्रियां पुण्यश्रेयसी सुकृतं वृषः मुत्प्रीतिः प्रमदो हर्ष प्रमोदामोदसम्मताः
स्यादानन्दधुरानन्दः शर्मसातसुखानि च श्वश्रेयसं शिवं भद्रं कल्याणं मङ्गलं शुभं भावुकं भविकं भव्यं कुशलं क्षेममस्त्रियां शस्तं चाथ त्रिषु द्रव्ये पापं पुण्यं सुखादि च मतल्लिकामचर्चिका प्रकाण्डमुद्धतल्लजौ प्रशस्तवाचकान्यमोन्ययशुभावहो विधिः दैवं दिष्टं भागधेयं भाग्यं स्त्रीनियतिर्विधिः हेतुर्नाकारणं बीजं निदानं त्वादिकारणं क्षेत्रज्ञ आत्मा पुरुष प्रधानं प्रकृतिस्त्रियां विशेषकालिकोऽवस्था गुणा सत्वं रजस्तमः जनुर्जनन जन्मानि जनिरुत्पत्तिरुद्भवः प्राणीतु चेतनो जन्मि जन्तुजन्युशरीरिणः जातिर्जातं च सामान्यं व्यक्तिस्तु पृथगात्मदा चित्तं तु चेतो हृदयं स्वान्तं हृन्मानसं मनः इति कालवर्गः।